Hare Krishna, everyone. Nityananda Ashtakam. We all have learned 6 verses so far. Let us learn the 7th verse onwards today. Repeat after me. Natantam, Gayantam, Harim, Anuvadantam, Pati Pati, Vrajantam, Pashyantam, Swam Api, Na Dayantam, Janaganam, Prakurvantam, Santam, Sakaruna, Drigantam, Prakalanad, Bhaje Nityanandam, Bhajanataru, Kandam, Dhimahi, Nirvadhi, Niravadhi, sorry. Line by line जाएंगे. Natantam gayantam harim anuvadantam pati pati. Vrajantam pashyantam swam api na dayantam janaganam. Prakurvantam santam sakaruna drigantam prakalanad Bhaje Nityanandam Bhajanataru Kandam Niravati. Do line at a time. Natantam gayantam harim anuvadantam pati pati. Vrajantam pashyantam swam api na dayantam janaganam. Prakurvantam santam sakarunadrigantam prakalanat bhaje nityanandam bhajanataru kandam niravadhi. Pura shlok. Natantam gayantam harim anuvadantam pati pati. Vrajantam pashyantam swam apina dayantam janaganam. Prakurvantam santam sakarunadrigantam prakalanad. Bhaje nityanandam bhajanataru kandam niravadhi. इसका ट्रांसलेशन देखेंगे. 7th verse. I eternally worship Sri Nityananda Prabhu
the root of the tree of Krishna Bhakti, who wandered on every path in Bengal, dancing, singing, and calling out Hari Bol, Hari Bol, and who lovingly bestowed merciful sidelong glances upon those who were not compassionate to even their own selves. So let us learn the shloka in the tune. Verse number 7. Natantam gayantam harim anuvadantam pati pati. Natantam gayantam harim anuvadantam pati pati. Rajantam pashyantam swam api na dayantam janaganam. Vrajantam pashyantam swamapi na dayantam janaganam. Prakurvantam santam sakarunadrigantam prakalanat. Prakurvantam santam sakarunadrigantam prakalanat. भजे कहाँ से डिस्टर्बेंस इतना आ रहा है? उनको म्यूट कर. भजे नित्यानंदम भजन तरुकंदम निरवधि. भजे नित्यानंदम भजन तरुकंदम निरवधि. दो लाइन. नटंतम गायंतम हरिम अनुवदंतम पति पति. व्रजंतम पश्यंतम स्वमपि न दयंतम जनगणम. There appears to be disturbance. Natantam gayantam harim anuvadantam pati pati. Vrajantam pashyantam swamapi na dayantam janaganam. Prakurvantam santam sakarunadrigantam prakalanat. Bhaje nityanandam bhajanatarukantam niravadhi. Prakurvantam santam sakarunadrigantam Prakurvantam santam sakaruna Drigantam. Prakurvantam santam sakaruna drigantam prakalanat. Bhaje nityanandam bhajanatarukantam niravadhi.
प्रकुर्वन्तं सन्तं सकरुणदृगन्तं भजे पुरश्लोक नटन्तं गायन्तं हरिम् अनुवदन्तं पति व्रजन्तं पश्यन्तं स्वमपि न दयन्तं जनगणम् प्रकुर्वन्तं सन्तं सकरुणदृगन्तं प्रकलनात् भजे नित्यानन्दं भजन तरुकन्दं निरवधि नटन्तं गायन्तं हरिं वदन्तं पति भजन्तं पश्यन्तं स्वमपि न दयन्तं जनगणं कुर्वन्तं सकरुणदृगन्तं प्रकलनात् One more time, full slow. नटन्तं गायन्तं हरिम् अनुवदन्तं पति व्रजन्तं पश्यन्तं स्वमपि न दयन्तं जनगणम् प्रकुर्वन्तं सन्तं सकरुणदृगन्तं प्रकलनात् भजे नित्यानन्दं भजन तरुकन्दं निरवधि नटन्तं गायन्तं हरिमनुवदन्तं पति व्रजन्तं पश्यन्तं समपि न दयन्तं जनगणं प्रकुर्वन्तं सन्तं सकरुणदृगन्तं प्रकलनात् भजन तरुकन्दं Next verse, which is also the last one. Last name, 8th one. Subibranam. Bhratuhu. Karasarasijam. Komalataram. Mitho. Vaktralokochalita. Paramananda. Hridayam. Brahmantam. Madhuryair. Ahaha. Madayantam. Purajanan. Bhaje. Nityanandam. Bhajana tarukandam. Niravadhi. Line by line. Subibranam pratu karasarasijam komalataram. Mitho vaktraloko chalita paramananda hridayam. Brahmantam madhuryet ahaha madayantam purajanan. Bhaje nityanandam.
భజనతరుకందం నిరవధి. భజే నిత్యానందం భజనతరుకందం నిరవధి. दो लाइन. सुबिभ्राणं भ्रातु करसरसीजं कोमलतरं मिथो वक्त्रालोकोच्चलित परमानंद हृदयम्. सुबिभ्राणं भ्रातु करसरसीजं कोमलतरं मिथो वक्त्रालोकोच्चलित परमानंद हृदयम्. भ्रमन्तं माधुर्यैर् अहह मदयन्तं पुरजनान् भजे नित्यानन्दं भजनतरुकन्दं निरवधि. भ्रमन्तं माधुर्यैरहह मदयन्तं पुरजनान् भजे नित्यानन्दं भजनतरुकन्दं निरवधि. दो लाइन. सुबिभ्राणं भ्रातु करसरसीजं कोमलतरं मितो वक्त्रालोकोच्चलित परमानंद हृदयम्. सुबिभ्राणं भ्रातु करसरसीजं कोमलतरं मिथो वक्त्रालोकोच्चलित परमानंद हृदयम्. भ्रमन्तं माधुर्यैर् अहह मदयन्तं पुरजनान् भजे नित्यानन्दं भजनतरुकन्दं निरवधि. भ्रमन्तं माधुर्यैरहह मदयन्तं पुरजनान् भजे नित्यानन्दं भजनतरुकन्दं निरवधि. पूरा श्लोक. सुबिभ्राणं भ्रातु करसरसीजं कोमलतरं मिथो वक्त्रालोकोच्चलित परमानंद हृदयम्. भ्रमन्तं माधुर्यैर् अहह मदयन्तं पुरजनान् भजे नित्यानन्दं भजनतरुकन्दं निरवधि. सुबिभ्राणं भ्रातु करसरसीजं कोमलतरं मिथो वक्त्रालोकोच्चलित परमानंद हृदयम्. भ्रमन्तं माधुर्यैरहह मदयन्तं पुरजनान् नित्यानन्दं भजनतरुकन्दं निरवधि. का ट्रांसलेशन देखेंगे. वर्स नंबर 8. I eternally worship Sri Nityananda Prabhu, the root of the Krishna Bhakti tree, who held the supremely soft lotus hand of his brother Sri Gauranga Mahaprabhu, whose heart became filled with the highest bliss when the two brothers gazed into each other's faces, and who wandered here and there, delighting the townspeople with his sweetness. Tune में सीखेंगे. सुबिभ्राणं भ्रातु करसरसीजं कोमलतरं सुबिभ्राणं भ्रातु करसरसीजं कोमलतरं सुबिभ्राणं भ्रातु करसरसीजं कोमलतरं मिथो वक्त्रालोकोच्चलित परमानंद हृदयम्. मिथो वक्त्रालोकोच्चलित परमानंद हृदयम्. भ्रमन्तं माधुर्यैर् अहह मदयन्तं पुरजनान्
भ्रमन्तं माधुर्यमदयन्तं पुरजनान् भ्रमन्तं माधुर्यैरहमदयन्तं पुरजनान् भ्रमन्तं पुरजनान् भजे नित्यानन्दं भजन तरुकन्दं निरवधि भजे नित्यानन्दं भजन तरुकन्दं निरवधि भजे नित्यानन्दं भजन तरुकन्दं निरवधि भजे नित्यानन्दं भजन तरुकन्दं निरवधि। दो लाइन एक साथ। सुबिभ्राणं भ्रातुः करसरसीजं कोमलतरं मिथो वक्त्रालोकोच्चलित परमानंद हृदयम् सुबिभ्राणं भ्रातुरसिजं सरसिजं कोमलतरं परमानन्दहृदयं सुबिभ्राणं भ्रातुः करसरसीजं कोमलतरं मितो वक्त्रालोकोच्चलित परमानंद हृदयम् सुबिभ्रातुरसिजं कोमलतरं मितो वक्त्रालोकोच्चलित परमानन्दहृदयम् भ्रमन्तं माधुर्यैरहमदयन्तं पुरजनान् भजे नित्यानन्दं भजन तरुकन्दं धीमहि निरवधि भजे नित्यानन्दं भजन तरुकन्दं निरवधि भ्रमन्तं माधुर्यैरहमदयन्तं पुरजनान् भजे नित्यानन्दं भजन तरुकन्दं निरवधि भ्रमन्तं पूरा श्लोक। सुबिभ्राणं भ्रातुः करसरसीजं कोमलतरं मिथो वक्त्रालोकोच्चलित परमानंद हृदयम् भ्रमन्तं माधुर्यैरहमदयन्तं पुरजनान् भजे नित्यानन्दं भजन तरुकन्दं निरवधि पूरा श्लोक once again. सुबिभ्राणं भ्रातुः करसरसीजं कोमलतरं मिथो वक्त्रालोकोच्चलित परमानंद हृदयम् भ्रमन्तं माधुर्यैरहमदयन्तं पुरजनान् भजे नित्यानन्दं भजन तरुकन्दं निरवधि सुबिभ्राणं भ्रातुः करसरसिजं कोमलतरं मिथो वक्त्रालोकोच्चलित भ्रमन्तं माधुर्यैरहमदयन्तं भजे नित्यानन्दं भजन तरुकन्दं निरवधि।
Hare Krishna, can you hear? यस प्रभु जी। यस प्रभु जी। हाँ, बीच में थोड़ा ब्रेक हो गया। वर्स नंबर 9, लास्ट वर्स। रसानाम रसानाम आधारम आधारम रसिक रसिक वरसद वरसद वैष्णवधनम वैष्णवदनम रसागारम रसागारम सारम सारम पतित पतिता जतितारम स्थानम स्मरन्तः स्मरन्तः परम परम नित्यानन्दाष्टकम् नित्यानन्दाष्टकम् इदम् इदम् अपूर्वम् अपूर्वम् पठति यः पठतीयः तद् अङ्घ्रि तत्तन्त्री द्वन्द्वब्जम् तन्वज्वम् द्वन्द्वब्जम् द्वन्द्वज्वम् द्वन्द्वब्जम् द्वन्द्वज्वम् is द्वन्द्व and abjam together. द्वन्द्वब्जम् द्वन्द्वज्वम् पुरतु पुरतु नितरम् नितराम् I'm sorry नितराम् तस्य हृदये line by line रसानाम् आधारं रसिकवर सद्वैष्णवधनम् One more time. रसानाम् आधारं रसिकवर सद्वैष्णवधनम् वैष्णवधनम् रसागारं सारं पतित ततितारं स्मरन्तः रसागारं रसं ततितारं स्मरणम् You are not listening, saying fully. स्मरणम नहीं है, स्मरन्तः. Last. रसागारं सारं पतित ततितारं स्मरन्तः रसागारं सारं ततितारं स्मरणातः. Last word is स्मरणतः. स्मरणतः Third line. परम नित्यानन्दाष्टकम् इदम् अपूर्वं पठति यः परम नित्यानन्दाष्टकम् इदम् अपूर्वं पठति यः परम नित्यानन्दाष्टकम् इदम् अपूर्वं पठति यः तदङ्घ्रि द्वन्द्वाब्जं स्फुरतु नितरं तस्य हृदये Two line. रसानाम् आधारं रसिकवर सद्वैष्णवधनम् रसागारं सारं पतित ततितरं स्मरणतः
रसानाधारं रसिकरसवैष्णवदनं ततितारं स्मरणतः परं नित्यानन्दाष्टकम् इदम् अपूर्वं पठति यः तदङ्घ्रिद्वन्द्वाब्जं स्फुरतु नितरं तस्य हृदये। नित्यानन्दाष्टकम् इदम् अपूर्वं पठति यः तदङ्घ्रिद्वन्द्वाब्जं स्फुरतु नितरं तस्य हृदये। पूरा श्लोक। रसानाम आधारम रसिकवर सद्वैष्णवधनम रसागारम सारम पतित ततितारम स्मरणतः। Can you hear me or not? Yes, Prabhuji. Yes, Prabhuji. रसानां आधारम आधारं रसिकवर सद्वैष्णवधनं रसागारं सारं पतितततितारं स्मरणतः। ठीक है, अभी 2 लाइन आगे का 2 लाइन बोलता हूँ। परम नित्यानंदाष्टकम इदम अपूर्वम पठति यः तदङ्घ्रिद्वन्द्वाब्जं स्फुरतु नितरं तस्य हृदये। परं नित्यानन्दाष्टकम् इदम् अपूर्वं पठति यः तदङ्घ्रिद्वन्द्वाब्जं स्फुरतु नितरं तस्य हृदये। नितरा तस्य हृदये। रसानाम आधारम रसिकवर सद्वैष्णवधनम रसागारम सारम पतित ततितारम स्मरणतः। स्मतितारम तारमी करेक्ट। परम नित्यानंदाष्टकम इदम अपूर्वम पठति यः तदङ्घ्रिद्वन्द्वाब्जं स्फुरतु नितरं तस्य हृदये। रसानां आधारं रसिकवैष्णवधनं रसाकारं सारं पतितततितारं स्मरणतः। नन्दाष्टकम् इदम् अपूर्वं पठति यः तदङ्घ्रिद्वन्द्वाब्जं स्फुरतु नितरं तस्य हृदये। अभी इसका ट्रांसलेशन देखेंगे। 9th वर्स ट्रांसलेशन। Yes, Prabhuji, 1 minute. My screen is hanged. Okay, we will read the translation if at all. Ninth verse. May Shri Nityananda Prabhu place his lotus feet in the heart of one who lovingly recites this unprecedented Nityananda Ashtakam, which is the reservoir of rasa, the greatest treasure of the most exalted of Rasika Vaishnavas, and the storehouse of the essence of Bhakti Rasa. This Ashtaka is sung in the melody known as Sikharini. Now, let us learn this in their tone. Rasanam Adharam Rasika Varasat Vaishnavadhanam Rasanam Adharam Rasika Varasat Vaishnavadhanam
रसागारं सारं पतितततितारं स्मरणतः रसागारं सारं पतितततितारं स्मरणतः रसागारं सारं पतितततितारं स्मरणतः रसागारं सारं पतितततितारं स्मरणतः परं नित्यानन्दाष्टकम् इदम् अपूर्वं पठति यः परं नित्यानन्दाष्टकम् इदम् अपूर्वं पठति यः तदङ्घ्रिद्वन्द्वाब्जं स्फुरदतु नितरं तस्य हृदये तदङ्घ्रिद्वन्द्वाब्जं स्फुरदतु नितरं तस्य हृदये दो लाइन रसानाम् आधारं रसिकवर सद्वैष्णवधनम् रसागारं सारं पतितततितारं स्मरणतः रसानाम् आधारं रसिकवर सद्वैष्णवधनम् रसागारं सारं पतितततितारं स्मरणतः परम नित्यानन्दाष्टकम् इदम् अपूर्वं पठति यः तदङ्घ्रिद्वन्द्वाब्जं स्फुरदतु नितरं तस्य हृदये परम नित्यानन्दाष्टकम् इदम् अपूर्वं पठति यः तदङ्घ्रिद्वन्द्वाब्जं स्फुरतु नितरं तस्य हृदये पूरा श्लोक रसानाम् आधारं रसिकवर सद्वैष्णवधनम् रसागारं सारं पतितततितारं स्मरणतः परम नित्यानन्दाष्टकम् इदम् अपूर्वं पठति यः तदङ्घ्रिद्वन्द्वाब्जं स्फुरतु नितरं तस्य हृदये रसानाम्
रसिकवरसद्वैष्णवधनं रसागारं पतिततारं पूर्णं नित्यानन्दाष्टकं निदम् अपूर्वं पठति तस्य हृदये Pura shlok, one more. Rasanam adharam rasikavara sadvaishnavadhanam rasagaram saram patitataditaram smaranataha paramanityanandashtakam idam apurvam patati tadangridvandvabjam swaradatu स्फुरतु नितरं तस्य हृदये पतिततारं इति श्री वृंदावन 1 minute माताजी नीचे इति श्री वृंदावनदास ठाकुर रचितं नित्यानंदाष्टकं संपूर्णम् इति वृंदावनदास ठाकुर नित्यानंदाष्टकं पूर्णम् आज सीखा हुआ तीनों श्लोक एक बार मेरे से पारायण होगा. All of you just listen. Verse number 7 to 9 of Nityananda Ashtakam. Natantam gayantam harim anuvadantam pati pati vrajantam pashyantam swamapi nadayantam janaganam prakurvantam santam sakarunadrigantam prakalanat भजे नित्यानंदम भजन तरुकंदम निरवधि. वर्स नंबर 8. सुबिभ्राणम भ्रातुकर सरसीजम कोमलतरम मिथो वक्त्रालोकोच्चलित परमानंद हृदयम भ्रमन्तं माधुर्यैरहमदयन्तं पुरजनान् भजे नित्यानन्दं भजन तरुकन्दं निरवधि. रसानाम् आधारं रसिकवर सद्वैष्णवधनं रसागारं सारं पतितततितारं स्मरणतः परम नित्यानंदाष्टकम् इदम् अपूर्वं पठति यः तदङ्घ्रिद्वन्द्वाब्जं स्फुरतु नितरं तस्य हृदये. Repeat after me. Hare Krishna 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 Hare Hare हरे कृष्णा हरे कृष्ण कृष्ण हरे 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 रामा राम राम हरे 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 राम हरे राम